श्री गणेशाय नमः। श्री ऋणहर गणेश स्तोत्रम्। कैलास पर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गः शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः गणेश ऋणं छिन्धि वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणं मेरितं सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमेरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गः शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः गणेश ऋणं छिन्दी वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणं मेरितं सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमेरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतं। श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप छन्दः श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गः शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः गणेश ऋणं छिन्दी वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणं मेरितं सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः
पुरश्चरणमीरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम् श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप छन्दः श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गः शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः गणेशऋणं छिन्दी वरेण्यं हों नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणं मेरितं सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमेरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम् श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप छन्दः श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गः शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः
सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। गणेशऋणं छिन्दी वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। एकविंशतिसङ्ख्याभिः पुरश्चरणं मेरितं। सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमेरितं। लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग। उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया। तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गः शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं। ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। गणेशऋणं छिन्दी वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। एकविंशतिसङ्ख्याभिः पुरश्चरणं मेरितं। सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्।
अस्येवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम् श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप छन्दः श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गह शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः गणेश ऋणं छिन्दी वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणं मेरितं सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्येवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम् श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिवऋषिः अनुष्टुप छन्दः श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गह शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं
शम्भुना शम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। गणेश ऋणं छिन्दी वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणं मेरितं सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुत संख्याभिः पुरश्चरणमेरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नाय समायुक्तं प्रपच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। श्रीशिव उवाच सम्यग् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय। ॐ अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिव ऋषिः अनुष्टुप छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लोम बीजं गः शक्तिः गोमकीलकं मम ऋणनाशने जपे विनियोगः। अथ ध्यानम् सिन्दूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धेर्युतं तं प्रणमामि देवं। शिष्टयादौ ब्राह्मणा सम्यग् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देवा गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेत् नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। गणेश ऋणं छिन्दी वरेण्यं हों नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणं मेरितं सहस्रावर्तनात् सम्यग् षड्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने
धने धनपतिर्भवेत् अस्येवायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्मावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः